श्री गणेशाय नमः। अथ श्री विष्णोरष्टोत्तर शतनाम स्तोत्रम्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः। दामोदरो दीनबन्धु रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः। वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः। कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः। जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः। जानकी वल्लभो देवो जयरूपो जलेश्वरः। क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा। शेषशायी पन्नगारी वाहनो विष्टरस्रवाः। माधवो मधुरानाशो मोहदो मोहनाशनः। दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः। सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः। नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः। हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः। सर्वदेवमयः श्रीशः सर्वाधारः सनातनः। साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः। यशोदातनयो योगी योगशास्त्रपरायणः। रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः। इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतम्। सर्वपापहरं पुण्यं विष्णोरमिततेजसः। दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं। सर्वसम्पत्करं सौम्यं महापातकनाशनं। प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः। तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः। दामोदरो दीनबन्धु रादिदेवोदितेः सुतः। पुण्डरीकः परानन्दः परमात्मा परात्परः। परशुधारी विश्वात्मा कृष्णः कलिमलापः। कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः। हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः। ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः। वामनो वेदवक्ता च वासुदेवः सनातनः। रामो विरामो विरजो रावणारी रमापतिः। वैकुण्ठवासी वसुमान् धनदो धरणीधरः। धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्। स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः।
कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात् विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः
दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः श्रेष्ठा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्
स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यचितो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात् विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यचितो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं
सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यचितो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात् विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यचितो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः
इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः
धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्य नाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात् विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यच्तो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः
रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्। विष्णुर्जिष्णुर्वषड्कारो देवदेवो वृषा कपिः दामोदरो दीनबन्धु रादिदेवोदितेः सुतः पुण्डरीकः परानन्दः परमात्मा परात्परः परशुधारी विश्वात्मा कृष्णः कलिमलापः कौस्तुभोद्भासितो रश्को नरो नारायणो हरिः हरो हरप्रियः स्वामी वैकुण्ठो विश्वतो मुखः ऋषिकेशो प्रमेयात्मा वराहो धरणीधरः वामनो वेदवक्ता च वासुदेवः सनातनः रामो विरामो विरजो रावणारी रमापतिः वैकुण्ठवासी वसुमान् धनदो धरणीधरः धर्मेषु धरणीनाथो ध्येयो धर्मभृताम्बरः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स्वर्गः सर्ववित् सर्वः शरण्यः साधुवल्लभः कौसल्यानन्दनः श्रीमान् रक्षः कुलविनाशकः जगत्कर्ता जगद्धर्ता जगज्जेता जनार्तिः जानकी वल्लभो देवो जयरूपो जलेश्वरः क्षीराब्धिवासी क्षीराब्धि तनया वल्लभस्तथा शेषशायी पन्नगारी वाहनो विष्टरस्रवाः माधवो मधुरानाशो मोहदो मोहनाशनः दैत्यारिः पुण्डरीकाक्षो यचितो मधुसूदनः सोमसूर्याग्निनयनो नृसिंहो भक्तवत्सलः नित्यो निरामयः शुद्धो नरदेवो जगत्प्रभुः हयग्रीवो जितरिपुर उपेन्द्रो रुक्मणीपतिः सर्वदेवमयः श्रीशः सर्वाधारः सनातनः साम्यः सौम्यप्रदः सृष्टा विश्वक्षेणो जनार्दनः यशोदातनयो योगी योगशास्त्रपरायणः रुद्रात्मको रुद्रमूर्तिः राघवो मधुसूदनः इति ते कथितं दिव्यं नाम्ना अष्टोत्तरं शतं सर्वपापहरं पुण्यं विष्णोरमिततेजसः दुःखदारिद्र्यदौर्भाग्यनाशनं सुखवर्धनं सर्वसम्पत्करं सौम्यं महापातकनाशनं प्रातरुत्थाय विप्रेन्द्र पठेदेकाग्रमानसः तस्य नश्यन्ति विपदां राशयः सिद्धिमवाप्नुयात्।